अध श्रीशनैश्चर अष्टोत्तरशतनामावलिः ॐ शनैश्चराय नमः ॐ शान्ताय नमः ॐ सर्वाभीष्टप्रदायिने नमः ॐ शरण्याय नमः ॐ वरेण्याय नमः ॐ सर्वेशाय नमः ॐ सौम्याय नमः ॐ सुरवन्द्याय नमः ॐ सुरलोकविहारिणे नमः ॐ सुखासनोपविष्टाय नमः ॐ सुन्दराय नमः ॐ घनाय नमः ॐ घनरूपाय नमः ॐ घनाभरणधारिणे नमः ॐ घनसारविलेपाय नमः ॐ खद्योताय नमः ॐ मन्दाय नमः ॐ मन्दचेष्टाय नमः ॐ महानीयगुणात्मने नमः ॐ मर्त्यपावनपादाय नमः ॐ महेशाय नमः ॐ छायापुत्राय नमः ॐ शर्वाय नमः ॐ शरतूणीरधारिणे नमः ॐ चरस्थिरस्वभावाय नमः ॐ चञ्चलाय नमः ॐ नीलवर्णाय नमः ॐ नित्याय नमः ॐ नीलाञ्जननिभाय नमः ॐ नीलाम्बरविभूषाय नमः ॐ निश्चलाय नमः ॐ वेद्याय नमः ॐ विधिरूपाय नमः ॐ विरोधाधारभूमये नमः ॐ भेदास्पदस्वभावाय नमः ॐ वज्रदेहाय नमः ॐ वैराग्यदाय नमः ॐ वीराय नमः ॐ वीतरोगभयाय नमः ॐ विपत्परम्पेशाय नमः ॐ विश्ववन्द्याय नमः ॐ गृध्नवाहाय नमः ॐ गूढाय नमः ॐ कूर्माङ्गाय नमः ॐ कुरूपिणे नमः ॐ कुत्सिताय नमः ॐ गुणाढ्याय नमः ॐ गोचराय नमः ॐ अविद्यामूलनाशाय नमः ॐ विद्याविद्यास्वरूपिणे नमः ॐ आयुष्यकारणाय नमः ॐ आपदुद्धर्त्रे नमः विष्णुभक्ताय नमः ॐ वशिने नमः ॐ विविधागमवेदिने नमः ॐ विधिस्तुत्याय नमः ॐ वन्द्याय नमः ॐ विरूपाक्षाय नमः ॐ वरिष्ठाय नमः ॐ गरिष्ठाय नमः ॐ वज्राङ्कुशधराय नमः ॐ वरदाभयहस्ताय नमः ॐ वामनाय नमः ॐ ज्येष्ठापत्नीसमेताय नमः ॐ श्रेष्ठाय नमः ॐ मितभाषिणे नमः ॐ कष्टौघनाशकर्याय नमः ॐ पुष्टिदाय नमः ॐ स्तुत्याय नमः ॐ स्तोत्रगम्याय नमः ॐ भक्तिवश्याय नमः ॐ भानवे नमः ॐ भानुपुत्राय नमः ॐ भव्याय नमः ॐ पावनाय नमः ॐ धनुर्मण्डलसंस्थाय नमः ॐ धनदाय नमः ॐ धनुष्मते नमः ॐ तनुप्रकाशदेहाय नमः ॐ तामसाय नमः ॐ अशेषजनवन्द्याय नमः ॐ विशेषफलदायिने नमः ॐ वशीकृतजनेशाय नमः ॐ पशूनां पतये नमः ॐ खेचराय नमः ॐ खगेशाय नमः ॐ घननीलाम्बराय नमः ॐ काठिन्यमानसाय नमः ॐ आर्यगणस्तुत्याय नमः ॐ नीलच्छत्राय नमः ॐ नित्याय नमः ॐ निर्गुणाय नमः ॐ गुणात्मने नमः ॐ निरामयाय नमः ॐ निन्द्याय नमः ॐ वन्दनीयाय नमः ॐ धीराय नमः ॐ दिव्यदेहाय नमः ॐ दीनार्तिहरणाय नमः ॐ दैन्यनाशकराय नमः ॐ आर्यजनगण्याय नमः ॐ क्रूराय नमः ॐ क्रूरचेष्टाय नमः ॐ कामक्रोधकराय नमः ॐ कलत्रपुत्रशत्रुत्वकारणाय नमः ॐ परिपोषतभक्ताय नमः ॐ परभीतिहराय नमः ॐ भक्तसङ्घमनोभीष्टफलदाय नमः इति श्रीशनैश्चर अष्टोत्तरशतनामावळीसम्पूर्णम्